वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला कृते सर्वेभ्यः सर्वाभ्यः स्वागतं सुस्वागतं च व्याहरामि। इदं प्रथमं पत्रं भवति। अस्य विषय भवति लघुशब्देन्दुशेखरस्य परिभाषा प्रकरणम्। अधुना सूत्रद्वयम् आधृत्य विचारः उपस्थाप्यते। प्रथमं सूत्रं भवति तस्मादित्युत्तरस्य, द्वितीयं सूत्रं भवति स्वरितेन अधिकारः। अस्य पाठस्य मुख्यांशाः एवं भवन्ति। तस्मात् इति सूत्रव्याख्यानम्, इति शब्दार्थविचारः, तस्मात् इति तात्पर्यम्, तस्मात् इति नानुकरणं, तस्मात् निर्दिष्टे इति अनयोः अन्वयः, परिभाषायाः लिङ्गम्, अंशत्रयम्, परिभाषाद्वयोः षष्टिप्रकल्पनम्, सूत्रार्थः। द्वितीयसूत्रस्य मुख्यांशः स्वरितेन पदस्य अर्थनिर्णयः, अधिकार अवधिनिर्णयः, स्वरितत्वनिर्णय उपायः। अनियमे नियमकारिणी परिभाषा। संदेहनिवर्तकानि नियमबोधकानि वाक्यानि परिभाषासूत्राणि इति उच्यन्ते। कानिचित् सूत्राणि सूत्रार्थबोधसमये तद् अन्वययोगिनं पदम् उपस्थापयन्ति। तस्मादित्युत्तरस्य इति सूत्रं नियमत्वं सम्पादयति। अत्र तस्मात् इति दिग्योगलक्षणा पंचमी। दिग्वाचक शब्दस्य यस्य कस्यचित् अनियतस्य अध्याहारे प्रसक्ते उत्तर शब्दस्य अध्याहारेण एव पंचमी साधनीया, न तु अन्य दिग्वाचक पदाध्याहारेण इति नियम विधानाय तस्मादित्युत्तरस्य इति सूत्रं प्रणीतं पाणिनिना। अतः अस्याः परिभाषायाः अनियमे नियमकारिणीत्वं सुसम्पन्नम्। अतएव परिभाषासूत्रम् इदम् इति सिद्धम्। परिभाषासूत्रं विधिसूत्रसमीपं गत्वा व्यवस्थापयति, नियमयति च। उदः स्थास्तम्भोः पूर्वस्य इति विधिसूत्रं वर्तते। अत्र उदः इति पंचम्यन्तं पदम्। अतः तस्मादित्युत्तरस्य इति परिभाषया अव्यवहितोत्तरयोः इति उपतिष्ठते। एवं च उद् युक्तस्थानम् इत्यत्र उदः अव्यवहितस्य उत्तरस्य स्था इत्यस्य पूर्वसवर्णः विधीयते। ततः आदेः परस्य इति परिभाषया स्था इत्यस्य आदेः सकारस्य स्थाने पूर्वसवर्णादेशः भवति। परन्तु उत् युक्तप्रस्थानम् इत्यत्र प्र इत्यस्य व्यवधानात् पूर्वसवर्णः न प्राप्नोति। अस्य सूत्रस्य अर्थः विविच्यते। इदं परिभाषासूत्रम्। अत्र सूत्रे त्रीणि पदानि सन्ति। तस्मात् इति पंचम्यन्तं पदम्, इति अव्ययपदम्, उत्तरस्य इति षष्ट्यन्तं पदम्। तस्मिन्निति निर्दिष्टे पूर्वस्य इति सूत्रात् निर्दिष्टे पदम् अनुवर्तते। पूर्वसूत्रात् अनुवर्तमानं निर्दिष्टपदं पंचम्यन्ततया विपरिणम्यते। निर्दिष्टे इति पदं निर्दिष्टात् इत्यर्थकम्। सा च निर्दिष्टात् इति एतद् घटक पंचमी
दिग्योगलक्षणा भवति। यतो हि दिग्वाचकपदोत्तरपदस्य योगे अन्यारादिर्तरेतर्दिक् शब्दांचूतरपदादाहि युक्ते इति सूत्रेण पंचमी विधीयते। तस्मात् तत्शब्दार्थः पंचम्यन्तं पदम् इति शब्द संबंधात् पंचम्यंत पदबुद्ध्यार्थः तत्शब्दः। अतः अव्यवहित उच्चारित पंचम्यंत पदबुद्ध्यार्थात् परस्य यत्कार्यं तत् उतस्य इत्यर्थः। अतएव पंचमी निर्देशेन क्रियमाणं कार्यं वर्णान्तरेण अव्यवहितस्य परस्य ज्ञेयम् इति सिद्धान्तकौमुद्यां वृत्तौ दीक्षितेन लिखितम् अस्ति। तस्मादित्युत्तरस्य इति सूत्रे इति शब्दः वर्तते। इति शब्दस्य अर्थनिर्णयः विविच्यते। लोके शब्द प्रकारक अर्थ विशेष्यको उपस्थिति भवति। शास्त्रे तु अर्थ प्रकारक शब्द विशेष्यको उपस्थिति भवति। अतः राजश्वशुरात् यत् इत्यादौ राजशब्दात् यत् प्रत्ययो भवति। परन्तु इति शब्द समविव्याहारे लोके अर्थस्य विशेषणत्वं शब्दस्य विशेषत्वं समागच्छति। शास्त्रेपि शब्द प्रकारिका उपस्थितिः दृश्यते। इति शब्दयोगे विशेष्य विशेषणयोः विपर्यासो भवति। अतः तस्मादित्युत्तरस्य इति सूत्रे इति शब्दबलात् अर्थस्य प्राधान्यं स्वीकृतं। तस्मात् इत्यस्य पंचम्यंत पदार्थे इति अर्थः। तस्मात् इति इत्यस्य तात्पर्यम् उपस्थाप्यते। तस्मात् इति उत्तरस्य इति सूत्रे तत्शब्दस्य स्वतन्त्रस्य निर्देशः कृतः। स्वतन्त्रः बुद्धिस्थमर्थं परामृशति। सर्वनाम्नः बुद्धिस्थ परामर्शकत्वात् इति न्यायात्। अत्र पंचम्यन्तं बुद्धिस्थतया तदुपलक्षितं पंचम्यन्तं च पदम् अर्थः। इति शब्दबलात् पंचम्यन्त पदरूपार्थकस्य पंचम्यन्त पदबुद्ध्यार्थकत्वं सम्बध्यते। स्वतन्त्रस्य तत्शब्दस्य स्वीकारे एव अस्माकं लक्ष्यसिद्धिः जायते। अतएव अत्र स्वतन्त्रस्य सर्वनाम्नः निर्देशः कृतः सूत्रकृता पाणिनिना। यदि तस्मात् इत्यस्य शब्दस्वरूपत्वं स्वीक्रियेत तर्हि केवलं तस्मात् पदघटितेषु सूत्रेषु एव यं परिभाषा प्रवर्तेत, न तु अन्यत्र। यथा तस्मात् नुडचि इति सूत्रम् अस्ति, तस्मात् छसो नः पुंसि इति सूत्रं वर्तते, तस्मात् नुड् द्विहलः इति सूत्रम् अस्ति। एतेषु सूत्रेषु तस्मात् पदघटितेषु सूत्रेषु एव तस्मादित्युत्तरस्य इति परिभाषा प्रवर्तते। यतो हि येषु सूत्रेषु तस्मात् शब्दस्य श्रवणं भवति। स्वतन्त्रस्य तत्शब्दस्य स्वीकारे व्यवहिताश्च इति सूत्रं प्रमाणम्। ते प्राग्धातोः इति सूत्रं पाणिनिना प्रणीतं। धातोः प्राक् उपसर्गाः विधीयन्ते इति सूत्रार्थः। अस्य अपवादभूतं व्यवहिताश्च इति सूत्रम् अपि पाणिनिना प्रणीतं। ते प्राग्धातोः इति सूत्रे तस्मात् इति पदं न श्रूयते। अतः तस्मादित्युत्तरस्य इति परिभाषायाः उपस्थितिः न स्यात्।
एवं च व्यवहित अव्यवहितस्य धातोः प्राक् उपसर्गाः विधीयन्ते। अतः तस्मादित्युत्तरस्य इति परिभाषायाः उपस्थितिः न स्यात्। एवं च व्यवहित अव्यवहितस्य धातोः प्राक् उपसर्गाः विधीयन्ते। अतः व्यवहिते उपसर्ग प्रयोगार्थं व्यवहिताश्च इति सूत्रारंभ सामर्थ्यात् ज्ञायते यत् तस्मादित्युत्तरस्य इति सूत्रे तस्मात् इति स्वरूपग्रहणं न भवति। तथा च यत्र पंचम्यर्थबोधः तत्रैव तस्मात् इति परिभाषायाः उपस्थितिः भवति। अत्र सूत्रे तस्मादिति नानुकरणम् इति सिद्धान्तः। तस्मादित्युत्तरस्य इति सूत्रे तस्मात् इति न आनुपूर्वीपरकम् अर्थात् स्वरूपपरकम्, तत्शब्दस्य न अनुकरणम्। एतादृशम् अनुकरणम् अत्र नैव विवक्षितम्। अनुकरणे तु यत्र सूत्रे तस्मात् इति अनुपूर्वीरूपं श्रूयते तत्रैव इयं परिभाषा उपतिष्ठते। एवं च उदस्तास्तंभः पूर्वस्य इत्यादौ तस्मात् इति आनुपूर्वीरूपस्य श्रवणं न भवति। अतः यं परिभाषा न प्रवर्तते। परन्तु स्वतन्त्रस्य सर्वनाम्नः ग्रहणम् उदः इति पंचम्यन्तम् अस्ति। अतः एषा परिभाषा उपतिष्ठते। तस्मात् इत्यनेन साकं निर्दिष्ट इत्यस्य अन्वय प्रकारः विविच्यते। तस्मात् इति पंचम्यन्तं पदं तस्मिन् इति सूत्रात् अनुवर्तमानं निर्दिष्ट इति सप्तम्यन्तं पदं पंचम्यन्तेन विपरिणम्यते। अतएव तस्मात् इत्यनेन समान विभक्तितया निर्दिष्टात् इत्यनेन समानाधिकरण्येन अभेदान्वयो भवति। विशेष्य विशेषण पदयोः समानवचनकत्वे एव अभेदान्वयो जायते। तस्मात् इति विशेष्यवाचकं पदम्, निर्दिष्टात् इति विशेषणवाचकं पदम्, उभयोः विशेष्य विशेषणवाचक पदयोः पंचम्यन्तत्वात् समानाधिकरण्येन अन्वयो भवति। अस्याः परिभाषायाः लिंगम् आलोच्यते। तस्मात् इति परिभाषायाः पंचम्यन्तपदस्य अर्थः एव उपस्थापकं लिंगम्। पंचम्यन्तपदस्य अर्थोपस्थितिः अस्याः लिंगम्। अत्र दिग्योगलक्षणा पंचमी स्वीकृता। अतएव दिग्योगलक्षण पंचम्यामेव अस्याः परिभाषायाः प्रवृत्तिः स्यात्। तेन अनुनासिकात् परो अनुस्वारः इत्यत्र अस्याः परिभाषायाः प्रवृत्तिः नैव भवति। किं कारणम्? अनुनासिकात् इति पंचम्यन्तं पदम् अस्ति, तथापि अत्र यं परिभाषा न प्रवर्तते। यतोहि अनुनासिकात् इत्यत्र ल्यवलोपे कर्मणि अधिकरणे च इति सूत्रेण ल्यवन्तार्थ योगे पंचमी विहिता। अत्र तु न दिग्योगलक्षणा पंचमी। अतः दिग्योगलक्षणायाः पंचम्याः अभावात् तस्मात् इति परिभाषा नोपतिष्ठते। उदस्तास्तंभः पूर्वस्य इति सूत्रे उदः इत्यत्र दिग्योगलक्षणा पंचमी विहिता। तत्र अन्यत दिक्शब्द अध्याहारे प्रसक्ते परशब्दस्य एव अध्याहारः कर्तव्यः इति तस्मात् इति परिभाषया नियम्यते। अव्यवहित उच्चारित पंचम्यन्त पदबुद्ध्यर्थात् परस्य यत् कार्यं तद् उत्तरस्य इति अर्थः सम्पन्नः। अस्याः परिभाषायाः
अंशत्रयं वर्तते। यथा तस्मिन्नीति निर्दिष्टे पूर्वस्य इति परिभाषायाः अंशत्रयम् अस्ति, तथैव अस्याः परिभाषायाः तद् यथा परत्वम्, अव्यवहितत्वं, षष्ट्यंशश्च। यत्र यावानंशः सिद्धः तत्र तम अंशं विहाय अंशान्तरम् उपस्थापयति यं परिभाषा। यमः ह्रस्वादस्य मुन्नित्यम् इति सूत्रे अंशत्रयस्य उपस्थितिः भवति। परश्च इति सूत्रेण परन्त्वंशः सिद्धः षष्ट्यंशस्य बाधितत्वात् तस्य अंशस्य उपस्थितिः न भवति। उदस्थास्तम्भः पूर्वस्य इत्यत्र षष्ट्यंशस्य स्थास्तम्भः इति निर्देशात् षष्ट्यंश विकला उक्त परिभाषा परत्वम् अव्यवहितत्वम् इति अंशद्वयम् उपस्थापयति। यत्र यस्य अंशस्य आवश्यकता अस्ति तम् अंशं गृहीत्वा विधिसूत्रस्य अर्थनिर्णयः भवति। एकांशस्य उपस्थिति स्वीकारात् ते प्राग्धातुः इति सूत्रेण उपसर्गस्य प्राक् प्रयोगविधानेन परत्वांशस्य आवश्यकता नास्ति। अतः तस्मादिति परिभाषा केवल व्यवहितांशमात्रम् उपस्थापयति। अतः एकांश विकलापि परिभाषा उपतिष्ठते इति प्रकल्प्यते। तथा च अव्यवहितांशमात्रस्य उपस्थितौ व्यवहिते उपसर्गस्य प्रयोग न प्राप्नोति। अतः व्यवहिताश्च इति सूत्रम् आवश्यकम्। परिभाषाद्वयोः षष्ठी प्रकल्पकत्वं विचार्यते। तस्मिनिति परिभाषायाः तस्मादिति परिभाषायाश्च षष्ठी प्रकल्पकत्वं भाष्ये दर्शितम्। षष्ठी स्थाने योगा इति सूत्रात् षष्ठी इत्यनुवर्तते। सप्तम्यन्तार्थ निर्देशे तद अनन्तरस्य पूर्वस्य षष्ठी। यत्र षष्ठी तस्य कार्यम्। पंचम्यन्तार्थ निर्देशे तद अंतरस्य उत्तरस्य षष्ठी। यत्र षष्ठी तस्य कार्यम्। एतत् फलितार्थ कथनमेव सप्तमी स्वस्मात् पूर्वां षष्ठीं प्रकल्पयति। पंचमी स्वस्मात् परां षष्ठीं प्रकल्पयति। यत्र उभयनिर्देशः तत्र पंचम्याः एव प्रकल्पकत्वं परत्वात् साधितम्। यथा वमः ह्रस्वात् च अमुनित्यम्। इत्थं तस्मादित्युत्तरस्य इति सूत्रस्य व्याख्यानं सम्पन्नम्। अस्य सूत्रस्य यः निष्कर्षः अधुना उपस्थाप्यते। तस्मादिति उत्तरस्य इति परिभाषासूत्रम्। तस्मात् इत्यत्र पंचमी। तस्मिन्निति सूत्रात् निर्दिष्टे पदम् अनुवर्त्य पंचम्यन्तेन विपरिणमते। निर्दिष्टे इति पदं निर्दिष्टात् इत्यर्थकम्। तस्मादित्युत्तरस्य सूत्रे इति शब्दबलात् अर्थस्य प्राधान्यं स्वीकृतम्। तस्मात् इत्यत्र तत्शब्दस्य स्वतन्त्रस्य निर्देशः स्यात्। अत्र तस्मादिति पदं पंचम्यन्त बोधकम्। यत्र पंचम्यन्त बोधः तत्रैव तस्मात् इति परिभाषा उपतिष्ठते। तस्मात् इति न स्वरूपपरम्। निर्दिष्टात् इति पदेन साकं तस्मात् इत्यस्य अभेदान्वयो भवति। पंचम्यन्त पदस्य अर्थः अस्याः परिभाषायाः लिङ्गम्।
నిర్దిష్టాత్ ఇత్యత్ర దిగ్యోగలక్షణా పంచమి इति शब्दयोगे विशेष्य विशेषणयोः विपर्यासो भवति परत्वम् अव्यवहितत्वं षष्ट्यंशः इति अंशत्रयम् अस्याः परिभाषायाः वर्तते यत्र ल्यवलोपे पंचमी तत्र यं परिभाषा नोपतिष्ठते अनुनासिकात् परो अनुस्वारः इत्यत्र यं परिभाषा नोपतिष्ठते ल्यवलोपे पंचमी विधानात् एकांश विकलापि परिभाषा उपतिष्ठते उतरस्य इत्यत्र न स्थान षष्ठी अधुना यत् द्वितीयं सूत्रं स्वरितेन अधिकारः इति तस्य सूत्रस्य अर्थविचारः करिष्यते अस्य पाठस्य मुख्यांशाः भवन्ति सूत्रार्थः स्वरितेन पदस्य अर्थनिर्णयः अधिकारावधिनिर्णयः स्वरितत्वनिर्णय उपायः स्वरितेन अधिकारः इति परिभाषा सूत्रं सूत्रे अधिकारपदम् अस्ति परिभाषा अधिकारयोः को भेदः इति जिज्ञासा उदेति स्वस्थले एव स्थित्वा स्वगृह प्रकाशकः दीपः इव स्वस्थले एव स्थित्वा तत्तत् प्रदेशेषु स्वीय नियम बोधनेन विधिशास्त्र उपकारकं परिभाषा सूत्रम् विधिसूत्रैकवाक्यतया बोधजनकत्वम् अधिकारत्वम् अथवा स्वदेशे वाक्यार्थबोधकम् उतरसूत्रेषु स्वघटकपद समर्पकम् अधिकारसूत्रम् यथा चादयो वशत्वे प्रादयः इत्यादि सूत्रेषु प्राग्रीश्वरत् निपाताः इति सूत्रेण प्राक् निपाताः इति पदद्वयस्य समर्पणं क्रियते प्रतिसूत्रं गत्वा स्वसमर्प्य समर्पणेन विधि उपकारकम् अधिकारसूत्रं भवति अधिकार शब्दः कर्मसाधनः भावसाधनो वा अधिक्रियते इति अधिकारः अथवा अधिकरणम् अधिकारः अधिकारः नाम विनियोगः विनियोग लौकिको अधिकारः पतंजलिना अधिकार शब्देन प्रतियोगम उपस्थापनम उच्यते अधिकारः त्रिप्रकारः यथा कश्चित् एकदेशस्थः सर्वं शास्त्रम् अभिज्वलयति यथा प्रदीपः सुप्रज्वलितः सर्वं वेश्म अभिज्वलयति द्वितीयो यथा रज्ज्वादिबद्धं काष्ठम् अनुकृष्यते तद्वत् चकारेण अनुकृष्यते उदाहरणं यथा हसि च तृतीयस्तु सदृश्यते यश्चकारात् विनापि प्रतियोगम् उपतिष्ठते यथा अंगस्य इति केषाञ्चित् मते अधिकारो नाम उत्तरोत्तरगमनं परन्तु लक्षणमिदं प्रायिकं भवति यतो हि स्वरितत्व प्रतिज्ञा इति कारणेन न केवलम् अनुवृत्तिः भवति किन्तु अपकर्षोऽपि भवति मुग्धबोध भूमिकायां कातन्त्रवृत्तिटीकायाम् उक्तं यत् अधिकारः त्रिविधः सिंहावलोकिताख्यश्च मण्डूकप्लुतिरेव च गंगास्रोत इव ख्याता अधिकारो त्रयो मता अधुना सूत्रार्थः वैविच्यते अत्र सूत्रे पदद्वयम् अस्ति स्वरितेन इति तृतीयान्तं पदम् अधिकारः इति प्रथमान्तं पदम् समाहारः स्वरितः इति सूत्रोक्तः स्वरितः सूत्रविशेषः स्वरितपदम् अत्र स्वरितत्वधर्मपरं तच्च स्वरितपदं
अधिक्रियमाण पदघटक अजनिष्ठम अज्झल साधारणम अज्झल विशिष्टनिष्ठम बोध्यम स्वरितत्वयुक्तम शब्द स्वरूपम अधिकृतम बोध्यम इति सूत्रार्थ। स्वरितेन पदस्य अर्थः निर्णीयते। स्वरितेन इत्यत्र इत्थं भूतलक्षण इति सूत्रेण तृतीया विभक्ति। यथा जटाभिः तापसः इत्यत्र तृतीया तथैव अत्रापि इत्थं भूतः नाम किंचिद विशेष प्रकारं प्राप्तः स्वरितत्वं प्राप्तः तस्य लक्षणे तृतीया विभक्ति इत्यर्थः। लक्ष्यत्वम् अत्र ज्ञानजनक ज्ञान विषयत्वं तथा च स्वरितत्व ज्ञाप्यः अधिकारः। अधिकार ज्ञान जनकत्व ज्ञानम स्वरितत्व ज्ञानम तद विषयत्वं स्वरितस्य। स्वरितेन इत्यत्र तृतीया विभक्तेः वैशिष्ट्यम् अर्थः। स्वरितत्व विशिष्टः अधिकारः विनियोगः इत्यर्थः। अधिकार शब्दार्थः विवेच्यते। अधिकारश्च उत्तरोत्तर संबंधः। अत्र अधिकार शब्दः भावसाधनः अतएव विनियोगः अर्थः स्वीकृतः। निष्पादनम् अपि अर्थः कश्चित् उच्यते। विनियोग नाम स्वीय सूत्रोत्तर सूत्रैकवाक्यतया विवक्षित वाक्यार्थ निष्पादनम्। यत्र पूर्वत्र विनियोगः तत्र पूर्वसूत्रैकवाक्यता इति विवक्षितम्। यथा रायोहलि इति सूत्रस्थ हलि इति पदम् अष्टनः आविभक्तौ इति पूर्वसूत्रं प्रति आगच्छति। अतः पूर्वसूत्रैकवाक्यतया हलादौ विभक्तौ इति अर्थः क्रियते। अतएव प्रत्ययः परश्च इत्यस्य अधिकारः अष्टाध्यायी ग्रन्थस्य तृतीय अध्यायस्य प्रारंभात् पंचमाध्यायस्य समाप्तिं यावत् गच्छति। एवं च धातोः इत्यस्य अधिकारः तृतीयाध्यायस्य समाप्तिं यावत् प्रवर्तते। अंगस्य यस्य पदस्य इत्यादीनाम् अधिकारः दूरं वर्तते। अतः अधिकार शब्दस्य व्युत्पत्तिः इत्थं करणीया। अधिक्रियते उत्तरसूत्र व्यापृतित्वेन पठ्यते इति अधिकारः। पूर्वसूत्रस्य उत्तरसूत्रे अनुवृत्तिः भवति व्यापृतिः। विनियोगः नाम उत्तरत्र अनुवृत्तिः क्वचित् पूर्वत्रापि अनुवृत्तिः। अधिकारस्य अवधिः कियद्दूरम् इति विचारः प्रस्तूयते। कस्य अधिकारसूत्रस्य अवधिः कियद्दूरम् इति प्रश्नः आयाति। केषुचित् स्थलेषु अवधिः निर्दिष्टः कुत्रचित् अवधिः नैव निर्दिष्टः। यथा प्राग्दिव्यतो अण् इत्यत्र दिव्यतेः प्राक् अणः अधिकारः इति अवधिः निर्दिष्टः पाणिनिना। परन्तु अंगस्य इत्यस्य अवधिः न निर्दिष्टः। यत्र अवधेः निर्दिशो न वर्तते तत्र स्वरितत्व प्रतिज्ञया अवधिज्ञानं कर्तव्यम्। अत्र विषये भाष्यकारादीनां व्याख्यानम् एव अस्माकं शरणं भवति। अथवा लक्षणया अधिकार शब्दः अधिकार गतिबोधकः। गतेः ज्ञानम् अर्थः। स्वरितत्व ज्ञाप्यम् अधिकार ज्ञानम्। अधिकं कार्यम् अधिकारः इति अर्थः महाभाष्यकृता प्रदर्शितः। तथा च
अधिक कार्यकत्वम् अधिकारः इत्यर्थः निष्पन्नः। एतादृशार्थ स्वीकारे गोस्त्रियोः उपसर्जनस्य इत्यत्र स्त्रियामिति अधिकृत्य विहितानां तावादि प्रत्ययानाम् एव ग्रहणं भवति, न तु स्त्रीबोधक सामान्यस्य स्वरूपस्य ग्रहणम्। एवं च गौणे इत्यर्थेपि शास्त्रप्रवृत्तिः स्यात्, तेन गौणाधारादेः अपि गंगायां घोषः इत्यादौ अधिकरणसंज्ञा सिद्ध्यति। पूर्वत्रासिद्धम् इत्यत्र त्रिपाद्यामपि पूर्वं प्रति परं शास्त्रम् असिद्धम् इति अर्थस्य लाभाय अधिकारसूत्रं स्वीकरणीयम्। सूत्रस्य किमपि प्रयोजनं नास्ति इति शंका उत्थापिता। अस्याः शंकायाः निराकरणाय तत्त्वबोधिनीकारेण उक्तं यत् स्वरितेन इत्यस्य स्थाने स्वरिते न इति अर्थः करणीयः। अर्थात् स्वरिते इति सप्तम्यन्तं पदं स्वरिते दृष्टे अधिकारो निवर्तते इत्यर्थः। कः स्वरितोऽधिकारार्थः कश्च तन्निवृत्त्यर्थः इत्यत्र व्याख्यानम् एव शरणम्। अधिकार शब्देन अनेके अर्थाः ज्ञायन्ते, तेन व्याख्यानेन अनुवृत्तेः निवृत्तिः सिद्धिः भवति। कियद्दूरम् अधिकारः इत्यस्मिन् विषये सूत्रस्य आश्रयणे अपि व्याख्यानातेव निर्णयः कर्तव्यः। एवं च अस्य अनुवृत्तिः इत्यपि व्याख्यानातेव अवगम्यते। वाक्यार्थबोधे पदार्थान्तरस्य आकांक्षा भवति। आकांक्षया अनुपस्थितस्य पदस्य कल्पना न समीचीना। पूर्वं श्रुतस्य एव अपेक्षणात् तेनैव आकांक्षा शान्तेश्च संभवात् अयम् अधिकारः व्यर्थः एव। अर्थात् व्याख्यानात् एव अनुवृत्ति अननुवृत्ति भवतः। अतः किम् अनेन सूत्रेण इति शंका जागर्ति। अत्र समाधानम् उपस्थाप्यते। अर्थान्तर संग्रहाय सूत्रमिदं प्रणीतं पाणिनिना। गौणे शस्त्र प्रवृत्ति बोधनम् अस्य कार्यम्। तथा च गौणमुख्य न्यायो यत्र नेष्यते अपादानादिकारकेषु तत्र स्वरितः पाठ्यः। अस्य न केवलम् अनुवृत्तिमात्र फलकत्वं किन्तु तत्र तत्र कार्य विशेष बोधनम् अपि प्रयोजनम्। अतः स्वरितेन अधिकारः इति सूत्रं न व्यर्थम्। अस्मिन्नेव सूत्रे अधिक कार्यकारित्व रूपम् अधिकार फलं प्रदर्शितं पतंजलिना महाभाष्ये। नागेशमते आधारोधिकरणम् इत्यत्र आधारपदे स्वरितत्व प्रतिज्ञया स्वरितत्व प्रतिज्ञायुक्त पदस्य अनेकार्थबोधकत्वेन आधारपदेन गौणाधारस्य मुख्य आधारस्य च अधिकरण संज्ञा सिद्धा। एवं च व्यवधानेन फलोत्पादके करणत्वबोधनाय तृतीयान्त प्रयोगस्य असाधुत्व प्रतिपादनं भवति साधकतम सूत्रे तम फलम्। एवं च साधकतम सूत्रे तमपग्रहण सामर्थ्यात् अन्यत्र स्वरितत्वं ज्ञायते न तु साधक शब्दे। किंच अधिकः कारः कृतिरियं यत् पूर्वः सन् परं बाधते तथा च
नुम चिर तृजवत भावेभ्यो नुट इत्यादि वार्तिके वक्ष्यमाण पूर्व विप्रतिषेधाः सर्वे संगृहीताः भवन्ति। तत्र स्वरितपाठेन एव गतार्थत्वम् अस्ति। स्वरितेन अधिकार इति सूत्रस्य उदाहरणम् उपस्थाप्यते। क्षतात् पूर्वस्य इति सूत्रं वर्तते। गसिङ्गसोश्च इति सूत्रात् गसिङ्गसोः इत्यनुवर्तते। तथा च ख्यत्य इति एतयोः गसिङ्गस् इति एताभ्यां समसंख्या सम्यात् यथासंख्य सूत्रेण ख्य शब्दात् परं पंचम्याः एकवचनस्थत्य शब्दात् षष्ट्या एकवचनस्य एव उत्तम स्यात्। परन्तु उभाभ्यां परस्य उभय विभक्ति एकवचनस्य उत्तम अस्माकम् इष्टं तच्च न संभवति। अतएव स्वरितेन इति अपकृष्यते इति क्षतात् इत्यादौ नाति प्रसंगः इति नागेशेन समाहितम्। अर्थात् स्वरितत्ववति यथासंख्यम् इति प्रवर्तते। कुत्र च स्वरितत्वं कुत्र च स्वरितत्वं नास्ति इति व्याख्यानतो निर्णयम्। स्वरितत्व निर्णय उपायः प्रदर्श्यते। अष्टाध्यायीस्थ सूत्रेषु स्वरित निर्देशो नास्ति। पाणिनिना स्वरितत्वयुक्त चिह्नेन पदं सूचितं स्यात्, परन्तु एतादृशः पाठो नोपलभ्यते। अतः सूत्रेषु स्वरितत्व निर्देशस्य ज्ञानाभावात् कथं तद् ज्ञातुं शक्यते वा इति जिज्ञासायां नागेशेन प्रोक्तं यत् तच्च अनुनासिक्यवत् प्रतिज्ञागम्यम् इति। यथा अनुनासिक विषये प्रतिज्ञानुनासिक्याः पाणिनीयाः इति नियमस्ति, तथैव अत्रापि प्रतिज्ञायते प्रतिज्ञा विषयी क्रियते इति प्रतिज्ञा। प्रतिज्ञानं च अत्र स्वरितपदेन कथनं व्यवहाररूपं वा। पतंजलि प्रभृतयः आचार्याः यत्र यत्र स्वरित निर्देशेन कार्यं कृतवन्तः तेषां व्यवहारात् अनुमीयते। इत्थं स्वरितेन अधिकारः इति सूत्रस्य व्याख्यानं सम्पन्नम्। अधुना निष्कर्षः उपस्थाप्यते। स्वरितेन अधिकारः इति परिभाषासूत्रं विधिसूत्रैकवाक्यतया बोधजनकत्वम् अधिकारत्वं स्वस्थले एव स्थित्वा तत्तत् प्रदेशेषु स्वीय नियमबोधनेन विधिशास्त्र उपकारकं परिभाषासूत्रं प्रतिसूत्रं गत्वा स्वसमर्प्य समर्पणेन विधिशास्त्र उपकारकम् अधिकारसूत्रं स्वरितपदम् अत्र स्वरितत्वधर्मपरम्। स्वरितेन इत्यत्र इत्थं भूतलक्षणे इति सूत्रेण तृतीया विभक्ति। ज्ञानजनक ज्ञान विषयत्वं लक्षणत्वं स्वरितत्व विशिष्टः अधिकारः विनियोगः। अधिकारश्च उत्तरोत्तर संबंधः। लक्षणया अधिकार शब्दः अधिकार गतिबोधकः। अधिकं कार्यम् अधिकारः, अधिक कार्यत्व ज्ञानम् अधिकारः। अतएव गौणाधारे गंगायां घोषः इत्यत्र अधिकरण संज्ञा सिद्ध्यति। स्वरित निर्देशे अनुवृत्ति निवृत्ति भवतः अर्थांतर संग्रहाय इदं सूत्रम् आवश्यकम्। गौण मुख्य न्यायो यत्र नेष्यते तत्र स्वरितः पाठ्यः। अपादान अधिकरण कारकादिषु अनुनासिकवत् पाणिनीयानां व्यवहारात् स्वरितत्व ज्ञानं जायते।